ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र 27तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 27तमे पाठे सर्वादौ वयं तावत् तत्र न सम्प्रसारणे सम्प्रसारणम् इति न अर्वणस्त्रसावनयः इति सूत्रविषये पठितवन्तः। प्रकृते तदेव नयारहितस्य अर्वन् इत्यस्य अङ्गस्य तृ इत्यन्तादेशः स्यात् न तु सौ इति तत्र अर्थः अस्माभिः यः दृष्टः। तत्र तृ इति यः आदेशः तत्र ऋवर्णः इति संज्ञकः भवति इति व्याख्यात्रा उक्तं त इत्येव अवशिष्यते। ततः तत्र अर्वन्तौ अर्वन्तः अर्वन्तम् अर्वन्तौ अर्वतः अर्वता अर्वतभ्याम् अर्वत्सु एतावत् पर्यन्तं सर्वाणि रूपाणि अस्माभिः अर्वन् इति शब्दस्य दृष्टानि। सुप्रत्यये परतः तु अयम् आदेशो न भवति, अतः तत्र अर्वा इत्येव भवति। ततः दलप्रयोजनं दृष्टं। दलप्रयोजने अनयः किम् इति तत्र पृष्ट्वा अनर्वा इति प्रयोगः भवति इति उक्तं। यज्ववत् नाम यज्वन् इत्यस्य शब्दस्य यथा रूपाणि तद्वद् अनर्वन् इत्यस्यापि शब्दस्य रूपाणि भविष्यन्ति। बहुवचने यज्वनः इति यथा न संयोगाद्वमन्तात् तद्वत् प्रकृतेपि अनर्वन् इत्यत्रापि न संयोगाद्वमन्तात् इत्यस्य प्रवृत्तौ तत्र अल्लोपोनः इति न भवति। अतः अन्यानि सर्वाणि अपि रूपाणि अत्र अस्माभिः दृष्टानि। किञ्च त्रादेशोऽपि न भवति। अर्वणः अर्वणस्तृ असौ अनयः अनयः इति तत्र उक्तम् इति निषेधत्वात्। तदनन्तरं पथिन् मथिन् ऋभुक्षिन् इत्यादयः ये नकारान्ताः शब्दाः सन्ति तेषु शब्देषु के के विशेषाः भवितुमर्हन्ति इति अस्माभिः पठितुम् आरब्धं। तत्र सर्वादौ पथिमथ्युर्भुक्षामात् इति यत् सूत्रं वर्तते तस्य सूत्रस्य विषये पठनम् आरब्धम्। तत्र पथिन् इत्यादीनां शब्दानां पन्थः पन्थानो इत्यादीनि रूपाणि साधनीयानि वर्तन्ते। अतः नूनमेव अत्र कश्चन विशेषस्तु भवत्येव। अतः तत्र नाम अस्य सूत्रस्य अर्थविवरणम् अस्माभिः सम्यक्तया ज्ञातव्यं भवति। यद्यपि मूले तत्र येषाम् आकारान्तः अन्तादेशः स्यात् सौपरे इति अर्थः दृष्टः, परन्तु तत्र कश्चन पूर्वपक्षः स्थापितः। कः? यत् नकारस्य स्थाने खलु अयम् आदादेशः विधीयते, एवं खलु? नकारस्तु अनुनासिकः, अतः आकारस्य अनुनासिकः आ इति तस्य नकारस्य स्थाने प्रवर्तेत, एवं खलु? निरनुनासिकः एव अयम् आदेशः कुतः? स्थानेन्तरतमः इति अस्ति खलु। प्रसङ्गे सति सदृशतमः आदेशः स्यात्। न तु तपरकरणत्वात्
अनुनासिकत्वस्य ग्रहणं न भवति इति वक्तव्यं। यतोहि तत्कालस्य विषये उच्यते। तेन अन्ये ये तत्स्वरगतधर्माः वर्तन्ते अनुनासिकादयः, ते तु गृह्यन्ते एव किल। अत एव तत्र तप्रस्तत्कालस्य इत्यत्र षण्णां संज्ञा इत्युक्तम्। एतादृशाः पूर्वपक्षाः उपस्थापिताः। अतः किञ्च तत्र इदं पूर्वपक्षिणः विषयः दृढतया श्रुतः अपि, यद्भोः अत्र अनुनासिकेन एव आकारेण भाव्यम्। परन्तु तथा न। भवता आक्षिप्ताः विषयाः अथवा पूर्वपक्षत्वेन स्थापिताः विषयाः समीचीनाः एव वर्तन्ते, तथापि तन्न भवति। कुतः? यतोहि तत्र आकारप्रश्लेषः मन्तव्यः अथवा क्रियते सूत्रकारेण। नाम आत् एवं सवर्णदीर्घेण आत् इति तत्र पठ्यते। प्रश्लेषः तत्र कृतः वर्तते। प्रश्लेषोऽयं कुतः कृतः वर्तते इति चेत् प्रकृते शुद्धस्य एव आ इत्यस्य विधानं भवतु। शुद्धस्य नाम निरनुनासिकस्य एव, सानुनासिकस्य आदेशत्वेन विधानं न भवतु, तदर्थम् इति तत्र समाधानम् उक्तम्। तस्मिन्नेव समाधाने वयम् अग्रे पठन्तः स्मः। तत्र पुनरपि केचन पूर्वपक्षाः, तेषां निरासादिकं तत्सर्वम् उच्यमानं वर्तते। सम्यक् तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अस्माभिः इत्थं पठिताः। आम्, तत्र समग्रं पक्षमेव पठामि एकं। न च ग्रहणकसूत्रे वर्णसामाम्नायिकत्वेन निश्चितस्य अणग्रहणस्य अप्रत्ययस्य इत्यस्य च तत्तपरसूत्रे अनुवृत्तेः आकारस्य इह अनण्त्वात् विधीयमानत्वात् च न तत्कारिति वाच्यं। तपरसूत्रे अणग्रहणस्य अप्रत्ययग्रहणस्य च अनुवृत्तौ मानाभावादिति भावः, अत्र तस्य अनुवर्तनं न भवति इति। तत्र प्रमाणं नास्ति इति। इत्यतः आदिति सवर्णदीर्घेण आकारान्तं प्रश्लिष्यते। ततश्च अनुनासिकरूपः, ततश्च अननुनासिकरूपः, अनुनासिक इति न अननुनासिक नाम निरनुनासिकरूपः आकारः भवति इति लभ्यते। सम्यक्। अग्रे न च सर्वादेशत्वं शङ्क्यम्, अर्थात् प्रकृते इदानीं प्रश्लेषेण तु आद्वयम् अत्र लब्धं खलु, तस्य स्थाने दीर्घादेशः जातः वर्तते। अतः एकाल्त्वात् तस्य आदेशस्य कथम्? अत्र तु प्रश्लेषद्वारा अन्यः अपि एकः आकारः वर्तते। अथ द्वयोः आ इत्यनयोः स्थाने आ इत्यनयोः स्थाने आ इति एकादेशः अत्र जातः वर्तते, वा न वा? तर्हि सोऽयमेकादेशः स्थानिवद्भावं यदि लभते तर्हि अनेकाल् आदेशः वर्तते। एषः अनेकाल् आदेशः यदि वर्तते तर्हि समग्रस्यापि पथिन् इत्यस्य स्थाने भवेत् इति शङ्का न कर्तव्या। कुतः न कर्तव्या? तस्यास्तु निरासः अग्रे वक्ष्यते। एतावान् नाम एतत् शङ्कोपस्थापनं यावत् अस्माभिः गतपाठे पठितम्। अयञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे 27तमः पाठः तत्र प्रवृत्तः। अधुना अस्माकं क्रमे हलन्तपुल्लिङ्गप्रकरणस्यास्य 28तमः पाठः अत्र आरब्धो भवति। समीचीनम्। अग्रिमपङ्क्तिं पठामः। कथयति
न च ह्यत्र न ह्यत्र वर्णद्वयं विधीयते। भोः भवान् अनेकाल् आदेशः अयं सर्वत्वा नाम सर्वादेशः स्यात्, सर्वस्यापि पथिन् इति शब्दस्य स्थाने स्यात् इति खलु भवता उच्यमानं वर्तते। तथा नास्ति, अत्र वर्णद्वयं न विधीयते। कुतः? अग्रे कथयति विशेषणविशेष्यभावेन अन्वयाभ्युपगमेन अनुनासिक आकारस्य एव विधानादिति भावः। तत्र मया अनुनासिकस्य इति पठितं, तथा नास्ति, अननुनासिकस्य इति अस्ति। पुनः पङ्क्तिं पठामि, सावधानं पश्यन्तु। समाधानपरा पङ्क्तिः या वर्तते। न ह्यत्र वर्णद्वयं विधीयते, तदनन्तरं पश्यन्तु। विशेषणविशेष्यभावेन अन्वयाभ्युपगमेन अननुनासिकाकारस्य नाम अननुनासिकः योऽयम् आकारः तस्य एकस्य एव विधानादिति भावः। स एक एव विधीयते, नाम प्रकृतेः विधीयते। कीदृशः विधीयते? अनुनासिकः विधीयते इति एकस्य एव आकारस्य विशेषणत्वेन अननुनासिकः इति विशेषणमत्र लभ्यते प्रश्लेषसामर्थ्यात्। प्रश्लेषस्य प्रकृते इदं प्रयोजनं नास्ति यत् अस्य आदेशस्य वर्णद्वयेन परिवर्तनं कर्तव्यं वर्तते, न। अतिरिक्तः प्रश्लेषस्तु प्रकृते केवलस्य अस्य एव सिद्धान्तस्य ज्ञापनाय वर्तते यत् प्रकृते निरनुनासिकः अथवा अननुनासिक एव आकारः प्रवर्तते। स च अननुनासिकः इति विशेषणं यद् वर्तते, नाम अयम् अनुनासिकः आकारः, अयम् आकारः कीदृशः? अनुनासिकः इति अनुनासिकशब्दद्वारा विशेषणत्वं यद्दत्तं वर्तते तद् एकस्य एव आकारस्य कृते प्रदत्तं वर्तते, द्वयोः आकारयोः कृते न प्रदत्तं वर्तते। अथवा प्रश्लेषसामर्थ्यात् तद् विशेषणत्वं द्वयोः आकारयोः न प्रवर्तते, एकस्य एव आकारस्य प्रवर्तते। अतः प्रकृते एकः एव आकारः विधीयते इति अभ्युपगमेन, नाम इति एवं रीत्या अत्र अवगमनेन, तच्च अवगमनं प्रश्लेषसामर्थ्यात् जायते अथवा भवति अस्माकम् इति भावः। कथयति अननुनासिकस्य एव आकारस्य अननुनासिक आकारस्य एकस्य एव विधानं, नाम एकः एव अत्र विधीयते, न तु द्वौ। अतः अत्र अनेकः आकारः वर्तते इति तु मा शङ्कताम्। अग्रे कथयति भाष्ये तु अनुनासिकविधेः सम्मतत्वे प्रतिपत्तिलाघवाय अनुनासिकस्य एव उयः ऊ इत्यत्र इव उच्चार्य विधानसम्भवात् तदनुच्चारणात् शुद्धः एव आकारः इह विधेयः इत्युक्तम्। भाष्ये किमपि कश्चन नाम समाधानान्तरम् उक्तं वर्तते। भाष्ये तु अनुनासिकविधेः सम्मतत्वे प्रतिपत्तिलाघवाय, नाम प्रतिपत्तिर्नाम निश्चयः, नाम अनुनासिको वा निरनुनासिको वा इति एतादृशनिश्चयः। परन्तु किमुक्तम्? अनुनासिकविधेः सम्मतत्वेन, अनुनासिकविधेः सम्मतत्वं भाष्ये उक्तं वर्तते। अथवा अनुनासिकविधेः सम्मतत्वेन, अनुनासिकविधिः अत्र भवेत् इति सम्मतत्वं यदि कस्य वर्तते तर्हि प्रतिपत्तिलाघवाय, नाम निश्चय अथवा विधानस्य लाघवाय अनुनासिकस्य एव उयः ऊ इत्यत्र इव उच्चार्य, नाम यथा उयः ऊ इत्युच्यते, एवं खलु? विधानसम्भवात् तदनुचारणात्
तद् अनुच्चारणं तस्य अनुच्चारणात् शुद्धः एव आकारः इह विधेयः इत्युक्तम्। इदानीं भाष्ये तत्र प्रसङ्गः कः इति तु द्रष्टव्यम् अस्ति। एवं किल? वस्तुतः अस्माभिः तत्र ऊयः ऊ इति यत् पठितं किल, तत्र तु ऊयः इतौ दीर्घः अनुनासिकः प्रगृह्यश्च ऊ इत्ययम् आदेशः वा स्यात्, विकल्पेन स्यात्। नाम विकल्पविधिः तत्र दृष्टः। भाष्यस्य एषा पङ्क्तिः अत्र या उक्ता एतेन, तत्र एकस्तु विरोधाभासः दृश्यते। नाम तत् कुतः नाम अत्रत्यं भाष्यम् अस्माभिः नाम पूर्णतया न दृष्टं सद्यः। क्वथ्यं भाष्यं पथिमत्र्युभुक्षामः, तत्र कः प्रसङ्गः वर्तते, कस्मिन् प्रसङ्गे इदमुक्तं वर्तते, कथं तत्र पूर्वम् अनुनासिकस्य विधेयः सम्मतत्वं प्रतिपाद्य प्रतिपत्तिलाघवाय अनुनासिकस्य एव ऊयः ऊ इत्यत्र तुलनां कृत्वा अथवा तत्र उपमां विधाय यथा तत्र तथा अत्र विधानसम्भवात् तदनुच्चारणात् शुद्धः एव आकारः, नाम शुद्धः एव आकारः भवति, निरनुनासिकः आकारः न भवति इति तत्र कथं सिद्धान्तः प्रतिपादितः वर्तते इति तु तत्रत्यं भाष्यं पङ्क्तिशः पठद्भिः यदा अवगम्यते तदा एव अस्माभिः वक्तुम् अपि शक्यम्। अतः अस्याः पङ्क्तेः पूर्णतया रहस्योद्घाटनं, रहस्यविमोचनं तत्र पथिमत्र्युभुक्षामात् इति सूत्रं क्रमशः यावता तत्र न पठ्येत तावता भवितुं नार्हेत्। तथापि यावच्छक्यम् अत्र या पङ्क्तिः भाष्यस्य आनीय उक्ता अथवा तत्रत्यः सिद्धान्तः यः उक्तः तत्र यावच्छक्यं समाधानं तु कर्तुं शक्यते, नाम समन्वयनं तु कर्तुं शक्यते। नाम तत्र अनुनासिकविधेः सम्मतत्वे, नाम अनुनासिकविधिः अत्र भवति इति यदि सम्मतत्वं भवति, अनुनासिकविधिरपि अत्र भवितुम् अर्हति, प्रश्लेषादिकं नास्ति इति यदि कथ्यते, प्रतिपत्तिलाघवाय, प्रतिपत्तेः तत्र लाघवार्थम्, एवं खलु, तत्र प्रतिपत्तिर्नाम तद् प्रवृत्तिः इत्यपि उच्यते, गौरवम् इत्यपि भवति, अथवा प्रवृत्तिरेव अत्र वक्तुं युज्यते। प्रवृत्तेः लाघवाय अनुनासिकस्य एव, नाम अनुनासिकं यद् वर्तते तस्य एव ऊयः ऊ इत्यत्र इव उच्चार्य, यदा ऊयः ऊ इति उच्चार्यते, विकल्पेन उच्चार्यते, परन्तु तत्र एवं किल, अस्माभिः भवन्तः स्मरेयुः तत्र प्रकृतिभावस्य अन्ते इदं पठितमासीत्, नैव तत्र न, अन्यत्र किल पठितमासीत्, सत्यम् उपान्तिमेषु सूत्रेषु पठितमासीत्। किं तत्र उक्तम्, ऊयः इतौ वा प्रागुक्तं कः, नाम प्रकृतिभावः, ऊ इति विधि, ततः ऊ इति पृथक्तया व्याख्यातं खलु, ऊयः इतौ दीर्घः अनुनासिकः प्रगृह्यश्च खलु इत्ययम् आदेशः वा स्यात्, विकल्पेन स्यात्। तर्हि अत्र यदि तस्य अर्थमादाय पङ्क्तेः समन्वयनाय यत्नं कुर्मः, प्रकृते किं कथयति, अनुनासिकस्य एव नैव किमुक्तम्, आम्, भाष्ये तु अनुनासिकविधेः सम्मतत्वे प्रतिपत्तिलाघवाय अनुनासिकस्य एव ऊयः ऊ इत्यत्र इव, नाम यथा तत्र तद्वत् अत्र, तर्हि प्रकृते पथिमत्र्युभुक्षाम् इति कथयेम, अत्रापि विकल्पेन खलु उच्यते, इत्यत्र इव उच्चार्य इति उच्चार्य विधानसम्भवात् तदनुच्चारणात्, नाम विधानसम्भवात् तस्य अनुच्चारणात् शुद्ध एव आकारः इह विधेयः, नाम विधानसम्भवात् पुनः तस्य अनुच्चारणमपि उच्यते, विधानसम्भवत्वमपि उच्यते, तस्य अनुच्चारणमपि उच्यते।
तर्हि नाम अनुच्चारणात् नाम तर्हि विकल्पः कश्चन नाम उयः उ इत्यनेन सह तुलना क्रियमाणा वर्तते यदि तर्हि अत्र विकल्पपक्षमादाय किमपि तस्य अनुच्चारणविषयः अपि पक्षे चर्चितः स्यात् नूनमेव भाष्ये अतः शुद्धः एव आकारः इह विधेयः इति उक्तम् उक्तं भोः परन्तु तत् किञ्चित् इतोपि सरलीकृत्य भवान् यदि अस्माकं कृते बोधयति स्म तर्हि भाष्यस्य स्वारस्यं ज्ञातं भवति स्म अस्तु तथापि एतेन इङ्गितं कृतम् अस्माकं कृते अतः इतोपि अधिकज्ञानाय वयं भाष्यम् उद्घाट्य अत्र पश्येम वस्तुतः किमपि वा उक्तं तत्र परन्तु ध्वनितं तु इदमेव नाम शुद्धः आकारः इह शुद्धः एव एवकारोपि तत्र लिखितः एतेन एव आकारः इह विधेयः इत्युक्तं तर्हि तत्र एवकारः दृश्यते नाम भाष्यमतेपि एवकारः दृश्यते तर्हि किं तत्र प्रश्लेषकल्पना न स्यात् वा नाम सा प्रश्लेषकल्पना ग्रन्थकारेण कृता अस्ति वा अथवा भाष्यस्य स्वारस्यम् अभिप्रायः प्रश्लेषे नाम आकारप्रश्लेषे एव अस्ति वा इत्यादिकं सर्वं ज्ञातुं भाष्यमेव अस्माभिः उद्घाट्य द्रष्टव्यं भवति अस्तु तथापि कथञ्चित् किञ्चित् वा अत्र भाष्यचर्चा कृता तया चर्चया इदं तु अस्माभिः ज्ञातं यत् शुद्धः एव आकारः विधीयते अनुनासिकस्तु न विशेषेण यदा भाष्यं पठिष्यते तदा ज्ञास्यते भवतु नाम सद्यः अग्रे गच्छामः कथयति तपरकरणं तु उच्चारणार्थमेव प्रकृते तपरकरणं यद् कृतं वर्तते तत्तु उच्चारणसौकर्याय एव वर्तते वस्तुतः तस्य प्रयोजनं विशेषेण किमपि नास्ति इति उच्चारणार्थमेव अग्रे कथयति वस्तुतस्तु भाव्यमानेन सवर्णानां ग्रहणं न इति उच्यते विधीयमानं यद् वर्तते तेन सवर्णानां ग्रहणं न भवति इति परिभाषया एव नाम वस्तुतः अत्र प्रश्लेषादिकस्य अपेक्षा अस्ति वा न वा इति अन्ततः किञ्चित् स्वाभिप्रायमपि प्रकटयति व्याख्याता स्वाभिप्रायं वा अथवा शेखरादिग्रन्थस्य अभिप्रायं वा इति तु उद्ग्रन्थान् दृष्ट्वापि वक्तुं शक्नुयाम् कथयति वस्तुतस्तु भाव्यमानेन सवर्णानां ग्रहणं न इति परिभाषया एव अनुनासिक आकारनिराससम्भवात् विधीयमानेन सवर्णानां ग्रहणं न भवति इति काचित् परिभाषा अपि वर्तते अनुनासिक आकारनिराससम्भवात् नाम अनुनासिकः योऽयम् आकारः वर्तते तस्य निरासः नाम निवृत्तिर्जायते निवृत्तेः सम्भवो भवति आकारप्रश्लेषो व्यर्थः आकारप्रश्लेषकल्पना न कर्तव्या एव भाव्यमानानां सवर्णानां ग्रहणं न इति तत्र वर्तते एवं खलु इदञ्च भाव्यमानं नाम अयञ्च आदेशः भाव्यमान एव वर्तते कथयति भाव्यमानः अण सवर्णान् न गृह्णाति इति पाठस्तु प्रामादिकः तन्नाम अस्याः परिभाषायाः विषये उच्यते भाव्यमानेन सवर्णानां ग्रहणं न अस्याः पाठः एवमपि दृश्यते क्वचित् किं भाव्यमानः अण सवर्णान् न गृह्णाति एवं रीत्या एषा परिभाषा न पठनीया परन्तु भाव्यमानेन सवर्णानां ग्रहणं न एवं रीत्या एव एषा परिभाषा युज्यते तत्रापि कारणानि सन्ति अस्तु अग्रे कथयति नाम अयं पाठस्तु प्रामादिकः भवति कथयति ज्यादादीयसः इति सूत्रे आदिति तपरकरणनिर्देशेन इयं परिभाषा ज्ञाप्यते तत्र आदग्रहणेन एषा परिभाषा ज्ञापिता भवति तद् अनुपदमेव अग्रिमप्रकरणेषु अथवा उद्ग्रन्थेषु द्रष्टुं शक्यते अथवा ज्यादादीयसः इति सूत्रं यदा पठिष्यते तदा वा स्पष्टतां गच्छेत विषयः अग्रे कथयति
ज्ञाप्यते। तदनन्तरम् उक्तं भाव्यमानेन सवर्णानां ग्रहणं न इत्येव भाष्यपाठात्। भाष्ये भाव्यमानेन सवर्णानां ग्रहणं न एवमेव एषा परिभाषा दृश्यते, न तु भाव्यमानः अणसवर्णान् न गृह्णाति इत्येवम्। एवम् एषा परिभाषा न वक्तव्या इत्यत्र स्यात् कश्चन दोषः। सः दोषः यदा चर्चयिष्यते तदा द्रक्ष्यामः। अस्तु, कथयति अणुदितसूत्रभाष्ये अपि अणग्रहणरहितायाः एव अस्याः परिभाषायाः पाठदर्शनाच्च इत्यास्तान् तावत्। नाम अणुदितसूत्रभाष्ये अपि अणरहितायाः एव अस्याः परिभाषायाः अणः ग्रहणं तत्र न दृश्यते इति भावः। अणरहिता एव एषा परिभाषा तत्र दृश्यते, तादृश्याः एव तत्र पाठः लभ्यते इत्यास्तान् तावत्। नाम एतावता विवरणेन अथवा विमर्शेन अत्र अलं पर्याप्तम्। अग्रे गच्छामः। आं, तर्हि एतावत् सर्वमपि श्रुत्वा अन्ततः निर्णयस्तु अथवा अस्माभिः किं ज्ञातम् एतावता इदमेव ज्ञातं। पथिमध्युभुक्षामात् इत्यत्र यः आकारः वर्तते सः आकारः निरनुनासिकः शुद्धः एव भवति, सानुनासिकः तु न भवति इति भावः। समीचीनम्। तर्हि तदेव कथयति अग्रे। नाम एतावता किं लब्धं, का स्थितिः लब्धा तद् कथयति। नकारस्य आत्वे पथि आ स इति स्थिते। नाम एषा स्थितिः तत्र लभ्यते। पथिन् इति नकारान्तः खलु शब्दः मूलतः, अतः तस्य नकारस्य तु आकारविधानं कृतम्। अतः पथि आ स इति स्थितिः तत्र लभ्यते। कथयति इति स्थिते अग्रे कथयति। नाम अत्र अग्रे केचन विशेषाः सन्ति। अग्रे सूत्रं वर्तते अथवा अग्रिमविधानानि तत्र वर्तन्ते। तत्र कथयति इतोत्सर्वनामस्थाने इति सूत्रं वर्तते। सूत्रे प्रथमं पदं भवति इतः। एवं खलु। षष्ठ्यन्तं पदं भवति। इदं षष्ठीविभक्तेः एकवचनान्तं भवति। द्वितीयं पदं भवति अत्। इदं प्रथमान्तं भवति। प्रथमाविभक्तेः एकवचनान्तं भवति। तृतीयं पदं भवति सर्वनामस्थाने। सप्तम्यन्तम् इदं भवति। व्याख्याता कथयति पथिमध्युभुक्षाम् इत्यनुवर्तते। यतोहि साक्षात् अग्रिममेव सूत्रं वर्तते। पथिमध्युभुक्षामात् इत्यस्मात् अग्रिममेव सूत्रं भवति, षडशीतितमं सूत्रम्। कथयति इति तपरकरणं स्पष्टतार्थं। नाम प्रकृते इतोत् इति इत्यत्र इति यत् पठितं वर्तते तत् स्पष्टतार्थं वर्तते अथवा उच्चारणार्थं वर्तते। कुतः? तपरकरणस्य यत् फलं भवति तत् फलम् अत्र नास्ति वा इति चेत् न, स्पष्टतार्थमेव। कुतः? पथ्यादिषु त्रिषु दीर्घप्लुतयोरसम्भवात्। पथिन् शब्दः, मथिन् शब्दः, ऋभुक्षिन् इति च यः शब्दः वर्तते, येषु त्रिषु अपि प्लुतः इकारः न भवितुमर्हति अथवा दीर्घो वा इकारः भवितुं नार्हति। तयोः असम्भवः। अतः तपरकरणम् अत्र न क्रियते चेदपि चिन्ता नास्ति। तथापि कृतं चेत् तत् स्पष्टतार्थम्। एवं किल। अग्रे कथयति
भाव्यमानत्वादेव सवर्णाग्राहकत्वे सिद्धे। भाव्यमानेन सवर्णानां ग्रहणं न इति परिभाषा खलु श्रुता अस्माभिः। भाव्यमानत्वादेव सवर्णाग्राहकत्वे सिद्धे नाम सवर्णस्य ग्रहणं न भवति इति कृत्वा अदितितपरग्रहणमपि स्पष्टतार्थमेव। नाम अत् यः वर्तते सोऽपि स्पष्टतार्थमेव वर्तते। भाव्यमानेन सवर्णानां ग्रहणं न इति च अणुदितसवर्णस्य च प्रत्ययः इत्यत्र अविधीयमानः अण् एतत् तुल्यार्थमेव कथयति, परन्तु तत्र अणग्रहणं वर्तते, अत्र अणग्रहणं नास्ति इत्यपि विशेषः वर्तते। अणग्रहणं कुतः न क्रियते तस्य समाधानम् उद्ग्रन्थेषु वर्तते। एवं किल, नाम विधीयमानः अनतिरिक्तः अपि कश्चन स्यात् यः स्वस्वर्णानां ग्रहणं कारयति, अतः तदर्थम् एषा परिभाषा वक्तव्या का, भाव्यमानेन सवर्णानां ग्रहणं न। अतः तत्र अनया परिभाषया एव अत्र अपि सवर्णस्य निवृत्तिः प्रदर्श्यते। एवं किल। तथापि अत्र तपरग्रहणं यद् कृतं तत् तपरग्रहणं तु स्पष्टतार्थं, न इदं तपरग्रहणमपि स्पष्टतार्थं। सूत्रे तपरद्वयमपि इतः इति अत् इत्यत्र च, इतः इत्यत्र अत् इत्यत्र च तपरद्वयमपि स्पष्टतार्थमेव, तावदेव। एवं किल। तदाह सूत्रार्थः अग्रे अत्र उच्यते। पथ्यादेरित्यादिना मूले अवलोक्यते। पथ्यादेः आदिना मथिन् शब्दोऽपि ग्राह्यः, ऋभुक्षिन् शब्दोऽपि ग्राह्यः। एवं खलु कथयति। पथ्यादेः मूले उक्तं पथ्यादेः इकारस्य आकारः स्यात् सर्वनामस्थाने परे इति। पथ्यादयः इति यत्र यः शब्दाः वर्तन्ते तयोः यः इकारः तस्य इकारस्य स्थाने आकारादेशः भवति, सर्वनामस्थानसंज्ञकः प्रत्ययः यदा परतः भवति तदा का स्थितिः आसीत् पूर्वं? पथि आस् इति आसीत्। पथि आस् इत्यवस्थायाम् इति समग्रायामपि अवस्थायां क्व इकारः अस्ति इति चेत् थकारात् परतः वर्तते। तस्य स्थाने अकारादेशः नाम अदादेशः विहितः केन? इतोत्सर्वनामस्थाने, परन्तु सर्वनामस्थाने परत एव भविष्यति इत्यपि स्मर्तव्यम्। तर्हि का स्थितिः लब्धा? पथ आ स् इति स्थितिः तत्र लब्धा। एवं खलु। अतः तस्यामपि स्थितौ अग्रे किमपि अन्यत् कार्यं कर्तव्यं वर्तते। यतोहि लक्ष्यं किमस्ति? पन्थाः। एतावता पन्थाः इति न सिद्धम्, एतावता तु पथ आस इत्येव सिद्धम्। अत्रैव यदि वर्णमेलनं कुर्मः, सस्यऋत्विसर्गे इत्यादिकं कुर्मः, तर्हि अत्रैव पथाः इत्येव भविष्यति। तत्तु नापेक्षितं, रूपमपेक्षितं पन्थाः इति। अतः अत्र सूत्रम् अग्रे आरभ्यते। तच्च भवति एवं थोन्थः इत्यस्ति। एवं किल। तत्र थः अन्थः पदद्वयं वर्तते। थः इति प्रथमं पदं भवति, षष्ठ्यन्तं पदं भवति तत्। तद् पदच्छेदं कृत्वा दर्शयति व्याख्याता। थहन्थ इति छेदः नाम थः इति एकं पदं, अन्थः
नथः अर्धनकारः वर्तते तत्र नथः इति द्वितीयं पदं कथयति थ इति षष्ठी थः इति प्रथमं यत् पदं वर्तते तत्र षष्ठी विभक्तिः वर्तते इति भावः द्वितीयं पदं किं तर्हि उक्तमेव खलु नथः तत्र प्रथमा विभक्तिः वर्तते यतोहि सः आदेशः वर्तते विधीयमानत्वात् नाम प्रथमान्तं तद् वर्तते तस्य विधीयमानत्वं वर्तते नाम विधीयते सः आदेशः विधीयते अत्र एवं किल तर्हि व्याख्याता कथयति आदेशे अकारः उच्चारणार्थः अत्र अकारः उच्चारणार्थः वर्तते वस्तुतः आदेशः व्यञ्जनद्वयसङ्घातरूप एव अर्थात् व्यञ्जनद्वयमेव तत्र वर्तते नकारः थकारश्च नथ इति आदेशः अयं वर्तते एवं खलु अपि च थस्य स्थाने एषः विहितः वर्तते स्थाने निर्दिष्टः वर्तते अत्र थ इति यद् व्यञ्जनं वर्तते पथ आस इत्यवस्थायां तस्य स्थाने एव इदं विधीयते समीचीनम् अग्रे किं कथयति व्याख्याता पश्यामः पथिमथिग्रहणम् अनुवर्तते प्रकृते पथिग्रहणं तद् पथिन् मथिन् इत्यनयोः अपि अनुवर्तनं भवति कुतः यतोहि तत्र साक्षात् इदमपि अग्रिमं सूत्रं भवति 87तमं सूत्रं तस्मिन्नेव अध्याये तस्मिन्नेव पादे च अग्रे कथयति ऋभुक्षिग्रहणं निवृत्तं नाम ऋभुक्षिन् इति तु नानुवर्तते तत्तु निवृत्तं कुतः कथयति तत्र थकाराभावात् एवं खलु नाम तत्र थकारः न सम्बध्यते इति कृत्वा थकारस्य अभावः तत्र वर्तते वा न वा थकारस्य वन्धादेशः विधीयते यदि थकार एव तत्र नास्ति तर्हि तस्य अनुवृत्त्यापि किं प्रयोजनं व्यर्थं खलु अत एव तस्य अत्र सम्बन्धः नास्ति अग्रे कथयति इतोत्सर्वनामस्थाने इत्यतः सर्वनामस्थानग्रहणम् अनुवर्तते ततः सर्वनामस्थानम् इत्यस्य च अनुवर्तनं भवति तदाह पथिमथोरित्यादिना मूले पश्यन्तु पथिमथोस्थस्य नथादेशः स्यात् सर्वनामस्थाने परे एवं खलु पथिन् मथिन् इत्यनयोः यः थकारः तयोः स्थाने नथ इति आदेशः भवति सर्वनामस्थानसंज्ञकः प्रत्ययः यदा परतः भवति तदा पन्था इति तर्हि इतः प्राक्तनस्थितिः का आसीत् पथ आस तत्र आरम्भात् कथयन्नस्ति पश्यन्तु नकारस्य आत्वे नाम केन पथिमथ्युभुक्षामात् इकारस्य अत्वे केन इतोत्सर्वनामस्थाने पथ आस इति खलु स्थितिः जाता थकारस्य नथादेशे नाम पथ आस इत्यवस्थायां थकारः यः वर्तते तस्य स्थाने नथ इति आदेशः एवं खलु पथ इत्यत्र इतोत्सर्वनामस्थाने इत्यनेन लब्धः यः अकारः इकारस्य स्थाने अकारः स तु तथैव स्थास्यति केवलः पथ इत्यत्र थकारः यः वर्तते तस्य एव स्थाने नकारथकारसङ्घातरूपः आदेशः अर्थात् नकारथकार इति व्यञ्जनद्वयरूपः आदेशः तर्हि का स्थितिः जायते प नथ
अर्थात् पन्थ आस तदेव कथयति व्याख्याता पन्थ आस इति स्थिते नाम इत्यवस्थायां सवर्णदीर्घे नाम पन्थ आ इत्यनयोः सवर्णदीर्घः भवति एवं किल कथयति ऋत्वविसर्गौ इति भावः सस्य ऋत्वविसर्गे सति तत्र पन्थाः इति रूपं सिद्धं भवति सम्यक् एतत् कार्यत्रयम् आत्वम् अपि च अत्वम् अपि च अन्धादेशः आत्वम् अर्थात् पथिमध्रुक्षामात् इति नैव तत्तु सौ परतः एव भविष्यति एतत् कार्यद्वयं किम् अत्वम् अर्थात् इतोत्सर्वनामस्थाने थोन्थः अन्धादेशश्च अत्वम् अन्धादेशश्च एतत् प्रथमाविभक्तेः एकवचनादारभ्य द्वितीयाविभक्तेः द्विवचनं यावत् भविष्यति नाम सर्वनामस्थाने परतः भविष्यत्येव एवं खलु अतः कथयति पन्थानौ इति नाम प्रथमाविभक्तेः द्विवचनस्य तत्र रूपं प्रदत्तं वर्तते कथयति पथिन् औ इति स्थिते सौ इत्युक्तेर्नात्वं नाम सौ इति यत्र उक्तं वर्तते इति कृत्वा आत्वं न भवति सम्यक् इतोतिति इकारस्य आत्वे तत्तु प्रवर्तते पथिन् औ इति खलु स्थितिः अतः तस्य अत्वं भवति का स्थितिः जायते पथन् औ इत्यवस्थायां कथयति थकारस्य अन्धादेशे का स्थितिः जाता पन्थ ओ न न न इतः पूर्वम् इतो सर्वनामस्थाने नैव एतदस्ति खलु किम् अस्माकं पथिन् औ इति स्थिते कथयति खलु सौ इत्युक्तेर्नात्वं नाम आत्वं नकारस्य आत्वं न भवति सम्यक् इतोदिति इकारस्य अत्वे सम्यगेव उक्तं खलु मया अस्तु तर्हि का स्थितिः जाता पथन् औ इति खलु स्थितिः जाता पथन् औ इत्यवस्थायां थकारस्य अन्धादेशः का स्थितिः जाता अधुना पन्थन् औ सम्यक् पन्थन् औ इत्यवस्थायाम् अग्रिमं कार्यं कथयति सर्वनामस्थाने च सम्बुद्धौ इति दीर्घे नाम पन्थन् इत्यत्र नोपधायाः नाम अकारस्य प्रकृते दीर्घः भवति पन्थान औ मेलनेन पन्थानौ इति रूपं तत्र सिद्धं भवति एवं खलु कथयति एवं पन्थानः नाम जसि परतः अपि इमानि कार्याणि यथा पूर्ववत् नाम अत्वं खलु थोन् तत्र इतोत्सर्वनामस्थाने इत्यनेन नकारस्य अत्वं नैव इकारस्य अत्वं थकारस्य च थोन्थ इत्यनेन धादेशात् पन्थानः इति प्रथमा विभक्तौ सम्बोधने तावत् हे पन्थाः हे पन्थानो हे पन्थानः एवं रीत्या रूपाणि सम्बोधने बोध्यानि एवं खलु तत्र सम्बोधनमस्ति चेदपि सौ परतः नाम सुप्रत्ययः परतः भवति तदा तदेव पथिमध्रुक्षामात् इत्यपि प्रवर्तते नैव किम् इतोत्सर्वनामस्थाने इत्यपि प्रवर्तते अपि च इदं थोन्थः इत्यपि प्रवर्तते अतः सम्बोधने अपि सम्बोधनप्रथमायामपि अत्र यथावत् रूपाणि सन्ति प्रथमावदेव रूपाणि सन्ति विकारः अन्या विकृतिः या कापि अत्र नास्ति इति भावः द्वितीयाविभक्तेः एकवचनं पन्थानं पन्थानौ मूले प्रदत्तं वर्तते पन्थानम् अत्र अम् विभक्तिः परतः भवति अन्यानि सर्वाणि अपि कार्याणि आत्वम् अत्वं अन्धादेशश्च एतत् सर्वमपि
पूर्ववदेव भवति, अत्र भेदो नास्ति। एवं किल। अग्रे कथयति शसादावचि विशेषमाह। नाम सर्वनामस्थाने परतः तु इमानि रूपाणि। इदानीं शसादयः विभक्तयः, तत्रापि शसादिष्वपि अजादयः सन्ति ये विभक्तयः, ते तासु विभक्तिषु परासु विशेषः कश्चन वर्तते। तत्र टेर् लोपः कर्तव्यः वर्तते। अतः तत्र कथ्यते, सूत्रमेव वर्तते, भस्य टेर् लोपः इति। सप्तमाध्यायस्य प्रथमपादस्य अग्रिममेव सूत्रं वर्तते। अत्र क्रमशः द्वित्राणि सूत्राणि अष्टाध्याय्याः क्रमानुसारं पठ्यमानानि वर्तन्ते खलु। तत्र गतसूत्रं सप्ताशीतम्, इदं तु अष्टाशीतं, नाम अग्रिममेव सूत्रं वर्तते इति भावः। सूत्रे त्रीणि पदानि वर्तन्ते। भस्य इति षष्ठ्यन्तं वर्तते, टेः इत्यपि षष्ठ्यन्तमेव वर्तते, लोपः इति तु प्रथमान्तं तत्र वर्तते। ततः सूत्रार्थः द्रष्टव्यः वर्तते। प्रकृते पथिमध्युः क्षामात् इत्यस्मात् पथिमध्युः क्षाम् इति अनुवर्तते। तदेव कथयति व्याख्याता अग्रे, पथ्यादेरिति इत्युक्त्वा, नाम मूलसूत्रार्थस्य यः आरम्भः कृतः तत्र पथ्यादेः इति कुतः आयाति इति चेत् तदेव पथिमध्युः क्षाम् इत्यनुवर्तते इति भावः। नाम ततः अत्र अनुवर्तनं भवति इति भावः। ततः अग्रे कथयति, सूत्रार्थं पश्यन्तु। आदौ तु भसौन्यकस्य पथ्यादेः टेर् लोपः स्यात्। पथ्यादयः त्रयः ये पठिताः ते यदा भसौन्यां प्राप्नुवन्ति, भसौन्यां कदा प्राप्नुवन्ति? यचि परतः, अर्थात् यकारादिः अथवा अजादिः प्रत्ययः परतः स्वादिषु सर्वनामस्थानभिन्नः यदा परतः भवति तदा। अतः भसौन्यकस्य पथ्यादेः टेर् लोपः स्यात्। अतः बहुवचनस्य विषयः वर्तते, नाम द्वितीया विभक्तेः बहुवचने पथिन् शस् इति भवति, तस्य अस् इति अवशिष्यते। पथिन् अस् इत्यवस्थायां भस्य टेर् लोपः, भसंज्ञा अस्ति एव, टेर् लोपः भवति। अतः टिभागः तत्र इन् वर्तते, तस्य लोपः भवति पथ् अस्, पथस् इति लभ्यते। सस्य ऋत्वे सर्वे सति पथः इति रूपं तत्र सिद्धं भवति। ततः पथा इति अस्ति अग्रे, तृतीया विभक्तेः एकवचनस्य रूपं कथयति। नाम रूपद्वयस्य विषये कथयन्नस्ति व्याख्यातो, यत्र द्वितीया बहुवचनान्तं तु अस्माभिः साधितं, परन्तु एषः द्वितीयान्तं तृतीयान्तं च युगपत् कथयन्नस्ति। कथयति पथिन् अस् पथिन् आ इति स्थिते इनो लोपे रूपद्वयमिति भावः। नाम उभयत्रापि इन् इति टिभागः यः वर्तते तस्य लोपो भवति, पथा इति रूपं सिद्ध्यति। मूले उक्तं खलु पथा पथः पथा पथिभ्याम् इत्यादि। अग्रे कथयति पथिभ्याम् इति कथयति न लोपे रूपम्, अर्थात् प्रकृते तत्र यः नकारः वर्तते तस्य लोपः भवति, टेर् लोपः क्षन्तव्यः, टेर् लोपः न भवति। कुतः न भवति? यतोहि भसंज्ञा नास्ति। भसंज्ञा नास्ति चेत् पदसंज्ञा तु अस्ति,
स्वादिषु सर्वनामस्थाने इत्यनेन पदसंज्ञा यदि अस्ति तर्हि प्रकृते इन् इत्यस्य पथिन् इत्यत्र यः नकारः वर्तते तस्य लोपार्थं न लोपः प्रातिपदिकान्तस्य इति सूत्रम् अत्र आगत्य नकारलोपं करोति। नाम तस्य सर्वाणि निमित्तानि अत्र लभ्यन्ते, अतः तस्य प्रवृत्तिर्जायते, अतः पथिभ्याम् इत्येव भवति। बहुवचने तु पथिभिः, तत्र मूले उक्तं खलु इत्यादि, नाम इत्यादिना आदिना तत्र किं ग्राह्यम्, आदिना तत्र तस्य अन्यानि अपि रूपाणि तत्र ग्राह्याणि इति भावः, अतः पथिभिः इति सिद्धं भवति। ततः चतुर्थी विभक्तेः एकवचने पथे इति एकं रूपं दत्तं तत्र, द्विवचने पथिभ्यां, बहुवचने अपि न लोपे सति पथिभ्यः, पञ्चमी विभक्तेः एकवचने तदेव भस्यटेर्लोपः इति यथा चतुर्थी एकवचने अपि प्रवृत्तं तद्वत् अत्रापि इन् इत्यस्य लोपः पथः, द्विवचने पथिभ्यां, बहुवचने पथिभ्यः, षष्ठी विभक्तेः एकवचने पथः, द्विवचनस्य रूपं व्याख्यायां दत्तं पथोः, बहुवचने पथां, सर्वत्र टेर्लोपः, सप्तमी विभक्तेः एकवचनस्य रूपं दत्तं तत्र पथि, द्विवचनस्य पथोः, बहुवचने अपि नकारस्य लोपे सति न, बहुवचने टेर्लोपः न भवति, न लोपः एव भवति, अतः पथिषु इति रूपं तत्र भवति। अग्रे कथयति एवं मन्थाः ऋभुक्षा इति, मूले पश्यन्तु, एवं मन्थाः ऋभुक्षाः, मथिन् इति शब्दात् मन्थाः, मन्थानो मन्थानः इत्यादीनि रूपाणि तथैव यथा अस्माभिः पथिन् शब्दस्य साधितानि। कथयति व्याख्याता मन्थदण्डवाची मथिन् शब्दः, मन्थदण्डः भवति खलु, मन्थनाय दण्डः प्रयुज्यते खलु, दध्नः मन्थनाय, क्षन्तव्यः, दध्नः मन्थनाय दण्डः प्रयुज्यते, तदर्थं मथिन् शब्दः प्रयुज्यते। कथयति अस्य आत्वं, नाम मथिन् शब्दः यः वर्तते तस्य आत्वं विधीयते, एवं खलु, अत्वं तदेव, आत्वं नाम पथिमध्रुभुक्षामात्, का स्थितिः जायते, मथि आसु अत्वम् इतो सर्वनामस्थाने, मथ आ स, तदनन्तरं कथयति अन्धादेशः, नाम थकारसन्धादेशः, मन्थ आ स टिलोपः, टिलोपश्च, टिलोपश्च प्रथमाविभक्तेः एकवचने टिलोपस्य किं कार्यमस्ति भो? अन्येषु रूपेषु टिलोपः भवितुमर्हति, प्रथमाविभक्तेः एकवचने तु टिलोपस्य विषयः नास्ति, नाम तदेव प्राक्तनविषयेषु अत्रापि ते विषयाः अथवा प्राक्तनविधानानि अत्रापि प्रवर्तन्ते, तेषु इमानि विधानानि वर्तन्ते, तेषु नाम आत्वमपि अस्ति, अत्वमपि अस्ति, अन्धादेशोऽपि वर्तते, टिलोपोऽपि वर्तते, अतः क्रमशः अग्रे मन्था मन्थानो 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 मथा मथा मथिभ्यः मथे मथः मथोः मथां मथि मथिषु इत्यादीनि रूपाणि सिद्ध्यन्ति इति भावः। सम्यक्, तद्वदेव इमानि अपि। तर्हि प्रथमा का, मन्थाः मन्थानो मन्थानः, सम्बोधनं किं, हे मन्थाः हे मन्थानो हे मन्थानः, एवं खलु। द्वितीया का, मन्थानं मन्थानो मथः, द्वितीयाविभक्तेः बहुवचने किं, मथः, व्याख्यातरापि समग्रा द्वितीया तत्र उक्ता वर्तते। तृतीया का, मथा मथिभ्यां मथिभ्यः, चतुर्थी का, मथेति एकं रूपं दत्तं तत्र, मथे मथिभ्यां मथिभ्यः, पञ्चमी का, मथः मथिभ्यां मथिभ्यः, षष्ठी का, मथः मथो मथां, सप्तमी का, मथि मथोः मथिषु,
इत्येवं मथिन् शब्दस्यापि रूपाणि भवन्तः जानन्तु, नास्ति क्वापि परिवर्तनम्। अग्रे कथयति, ऋभुक्षिन् शब्दस्तु इन्द्रवाची इत्यस्ति। इन्द्रार्थे प्रयुज्यते अयं शब्दः। कः शब्दः? ऋभुक्षिन् इति। कथयति, तत्र थोन्थः इति वर्जम् आत्वादि भवति। नाम थोन्थः इति एकः विधिः न भवति, अन्यत् तु सर्वं भवति। कुतः न भवति? असम्भवात्। असम्भवः कुतः? यतोहि थकारः एव नास्ति तस्मिन् शब्दे। पथिन् मथिन् इत्यत्र तु थकारः वर्तते, प्रकृते थकार एव नास्ति। वा न वा? तदेव कथयन् अस्ति। कथयति इति थोन्थः इति वर्जं नाम इति धादेशः न प्रवर्तते, आत्वादि भवति। आत्वा आत्वम् अत्वं वा एतत्तु सर्वं प्रवर्तते। कथयति, षात्परत्वान्नत्वञ्च, नाम तदेव षात्परत्वाद् रसाभ्यां नोनः समानपदे अथवा अटकुवाङ् व्यवायेऽपि यथा यथं यस्य यथा प्रवृत्तिः भवति तस्य तथा तत्र णत्वादिकं भवति इति भावः। सम्यक्। तर्हि ऋभुक्षाः इति अस्ति खलु, प्रथमाविभक्तेः एकवचनस्य रूपं प्रदत्तं, मूलेऽपि वर्दत्तं वर्तते। एवं मन्थाः इत्युक्त्वा तदनन्तरं ऋभुक्षाः एकं रूपं मूले प्रदत्तं वर्तते। तर्हि ऋभुक्षिन् सु आत्वं पथिमत्रुभुक्षामः, तर्हि भुक्षि आ सु, एवं खलु। ततः इतोत्सर्वनामस्थाने इत्यनेन इकारस्य अत्वं ऋभुक्ष आ सु, सवर्णदीर्घः, ऋभुक्षासु, सस्य ऋत्वविसर्गे सति ऋभुक्षाः इति रूपं तत्र सिद्धं भवति। एवं खलु। ऋभुक्षाः, ऋभुक्षाणौ इत्यादि तत्र द्विवचने ऋभुक्षाणौ इति च प्रयोगः भवति। एवं खलु। औ प्रत्ययः परतः भवति। ऋभुक्षा न, अत्र आत्मन् भवति इति विशेषः। अत्वं तु भवति। कथं ऋभुक्षाणौ इति सिद्धं? ऋभुक्षिन् औ आत्वं, ऋभुक्षि आ औ अत्वम्, अर्थात् इकारस्य अत्वं, ऋभुक्ष आ औ सवर्णदीर्घः, ऋभुक्षा औ न, परन्तु आत्वं न भवति खलु। सत्यम्, आत्वं न भवति। आत्वं न भवति। आत्वं तु सौ परतः एव अस्ति। नकारस्य आत्वं न भवति। तर्हि ऋभुक्षिन् औ अत्वं भवति। ऋभुक्षन् औ, तदनन्तरं सर्वनामस्थाने च असम्बुद्धो इति ननुपदा दीर्घः, ऋभुक्षान् औ, ऋभुक्षानौ, ऋभुक्षान् औ, आम्, रसाभ्यां रसाभ्यां नोणः समानपदे इत्यनेन सूत्रेण णत्वं भवति। ऋभुक्षाणौ इति रूपं तत्र सिद्धं भवति। ततः बहुवचने ऋभुक्षाणः, सम्बोधने हे ऋभुक्षाः, हे ऋभुक्षाणौ, हे ऋभुक्षाणः। द्वितीया ऋभुक्षाणं, ऋभुक्षाणौ, ऋभुक्षिन् शस् अस्ति खलु, टेर् लोपः, ऋभुक्ष अस्, ऋभुक्षस्, ऋभुक्षः, एवं रूपं भवेत् किल। ततः चतुर्थी ऋभुक्षा, ऋभुक्षिभ्यां, ऋभुक्षिभिः, चतुर्थी इति तृतीया सम्पन्ना। चतुर्थी ऋभुक्षे, एवं खलु, ऋभुक्षिन् ए, टेर् लोपः, ऋभुक्षे, ऋभुक्षिभ्यां, ऋभुक्षिभ्यः। पञ्चमी ऋभुक्षः, एवं खलु, ऋभुक्षिन् अस्, टेर् लोपः, ऋभुक्षस्, सस्य ऋत्वविसर्गस्य ऋभुक्षः, ऋभुक्षिभ्यां, ऋभुक्षिभ्यः, ऋभुक्षः, ऋभुक्षोः, एवं किल। ऋभुक्षां,
एवं किल ऋभुक्षि सप्तमी विभक्तेः एकवचने द्विवचने ऋभुक्षोः ऋभुक्षिषु अत्र टेर् लोपः न भविष्यति इत्येवं रीत्या अत्र अन्यानि रूपाणि ज्ञेयानि अत्र कश्चन विशेषः अग्रेपि उक्तः वर्तते तं वयम् अग्रिमे पाठे द्रक्ष्यामः अद्यतनपाठः अत्रैव उपसंह्रियते मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे अयम् 28तमः पाठः सम्पन्नतां गतः नमः सर्वेभ्यः श्रोतृभ्यः